सर्वेभ्यो नमो नमः। मित्राणि, विगते पाठद्वये वयम् अर्थावबोधः इति विषयस्य अंतर्गतं प्रथमे पाठे वाक्यस्य, पदस्य, महावाक्यस्य च स्वरूपं ज्ञातवन्तः। तदनन्तरं द्वितीये पाठे अर्थस्य वाच्य, लक्ष्य, व्यङ्ग्यान् त्रीन् भेदान्, तेषाम् अवबोधका तिस्रः शक्तिः, तिसृषु च आद्यायाः अविधायाः विषये अध्ययनं कृतवन्तः। अस्मिन्नेव क्रमे शक्तिग्रहस्य अष्टानाम् उपायानां विषयेपि ज्ञातवन्तः स्मः। अद्य वयम् अर्थावबोधक द्वितीयायाः शक्त्याः लक्षणायाः विषये चर्चां कुर्मः। अस्मिन् पाठे वयं लक्षणायाः लक्षणम्, अविधायाः तस्याः भेदा वयं पठितवन्तः। यत् अविधाशक्ति संकेतितार्थं प्रकटयति। अयम् अर्थः मुख्योर्थः कथ्यते। अयमेव वाच्योर्थः कथ्यते। शब्दस्य श्रवणाद् अनन्तरं सर्वप्रथमं यो अर्थः स्वाभाविक रूपेण बुद्धौ आयाति, सो अर्थः एव वाच्यो वा मुख्यो वा संकेतितार्थो वा भवति। अयम् अर्थः ईश्वरोद्भावितः अपि कथ्यते। शब्दस्य श्रवणादनन्तरं तत्कालम् अस्य अर्थस्य बोधः भवति। अस्य अर्थस्य आधारः शब्दः एव भवति। स शब्दः वाचक शब्दः मन्यते। कदाचित् एवमपि भवति यत् वक्त्रा प्रयुक्तस्य एकस्य पदार्थस्य अन्वयः वक्त्रा प्रयुक्तेन अन्येन पदार्थेन अन्यै पदार्थै वा न भवति। यथा कलिंगो साहसिकः। अत्र कलिंग पदस्य अर्थः कलिंग प्रदेशः अस्ति। साहसिका इत्यस्य पदार्थः अस्ति साहसयुक्तः जना। साहसा गुणः तु सजीवप्राणिनां धर्मः अस्ति। तस्य आक्षेपः देशे भवितुं न शक्यते। तथापि वयं लोके एतादृशान् प्रयोगान् पश्यामः। एतादृशेषु अभिधया शक्त्या अर्थावबोधः संभवः नास्ति। अतः द्वितीया शब्दशक्तिः स्वीक्रियते। सा अस्ति लक्षणा। लक्षणया वयं कलिंगपदस्य अमुख्यार्थं किन्तु मुख्यार्थेन सम्बद्धम् अन्यम् अर्थं स्वीकुर्मः। सा अर्थः कलिंगपदस्य भवति कलिंगदेशवासिनः पुरुषाः। अर्थात् कलिंगदेशवासिनः पुरुषाः साहसिकाः भवन्ति। एवमेव अन्यान् अपि प्रयोगान् वयं लोके शृणुमः। यथा पाञ्चालः वीरः, वङ्गालः बुद्धिमान्, ब्रिटिशः वा कूटनीतिज्ञः। एतादृशेषु स्थलेषु देशवाचिनः कलिंग, पाञ्चाल, ब्रिटिश आदयः शब्दाः स्वार्थं परित्यज्य अन्यस्य अर्थस्य बोधनं कुर्वन्ति। अस्य अमुख्यार्थस्य मुख्यार्थेन सह सम्बद्धस्य अर्थस्य प्रतीतिः लक्षणया एव भवति। लक्षणायाः लक्षणम्। अस्याः लक्षणायाः लक्षणं कुर्वन् साहित्यदर्पणकारः वदति, मुख्यार्थवादे तद्युक्तो ययान्योऽर्थः प्रतीयते रूढे प्रयोजनाद्वासौ लक्षणा शक्तिरर्पिता। अस्मिन् लक्षणे चत्वारि कारणानि उक्तानि सन्ति। प्रथमं कारणं मुख्यार्थस्य बाधः। द्वितीयं मुख्यार्थेन सह सम्बद्धस्य अन्यार्थस्य प्रतीतिः। तृतीयं रूढिः और चतुर्थम प्रयोजनम।
अत्र लक्षणायाः प्रथमं कारणम् अस्ति मुख्यार्थस्य बाधा, अर्थात सत्सु एतेषु चतुर्षु कारणेषु एव लक्षणाशक्तिः भवति। अर्थात लक्षणायाः कृते मुख्यार्थस्य बाधा भवेत्, अर्थात अन्वयानुपत्तिः भवेत्। यथा पूर्वस्मिन् उदाहरणे वयं दृष्टवन्तः यत् कलिङ्गः साहसिका इत्यत्र कलिङ्गपदस्य मुख्यार्थः कलिङ्गदेशः अस्ति। तस्मिन् साहसादीनां गुणानां संभावनम् एव नास्ति, अतः मुख्यार्थः न घटते। अयमेव मुख्यार्थस्य बाधा अस्ति। साम्प्रतं नवीनाः जनाः मुख्यार्थस्य बाधे अर्थात अन्वयानुपत्तेः स्थाने तात्पर्यानुपत्तिं वदन्ति। तेषां कथनमस्ति यत् अन्वयानुपत्तिम् एव वयं लक्षणायाः कारणं मन्स्यामहे तर्हि काकेभ्यो दधिरक्ष्यताम् इत्यादिषु उपादानलक्षणायाः स्थलेषु लक्षणायाः लक्षणं न घटिष्यते, यतोहि तत्र मुख्यार्थस्य बाधा तु अस्त्येव न। अत्र तु मुख्यार्थेन सह लक्ष्यार्थः भवति। अर्थात कश्चित् पुरुषः गृहस्य कृते आपणात् दधि क्रीत्वा बालकं वदति यत् काकेभ्यो दधि रक्ष्यताम्, अर्थात दध्ना रक्षणं काकेभ्यः करोतु इति वदति। अत्र काकेभ्यः रक्ष्यताम् इत्यस्य प्रयोगस्य अर्थः दध्युपघातकः इति अस्ति। अर्थात दध्युपघातकः कश्चिदपि भवेत्, तस्मात् दधि रक्ष्यताम्। अत्र दध्युपघातकः काकः अपि भवितुं शक्नोति, कश्चित् अन्यः वा भवितुं शक्नोति। यदि वयं मुख्यार्थस्य वादं करिष्यामः तर्हि तस्य तात्पर्यं भविष्यति यत् काकाद्दधि मा रक्ष, केवलम् अन्येभ्यः दध्युपघातकेभ्यः दधि रक्ष। अतएव अत्र नूतनाः वदन्ति यत् मुख्यार्थवादस्य अर्थः अत्र अन्वयानुपत्तिः नास्ति, अपितु तात्पर्यानुपत्तिः अस्ति। द्वितीयं कारणमस्ति मुख्यार्थेन सह सम्बद्धस्य अन्यस्य अर्थस्य प्रतीतिः। यथा कलिङ्गो साहसिकः इत्यस्मिन् उदाहरणे मुख्यार्थेन देशविशेषेण सह सम्बद्धस्य तत्रत्यानां निवासिनां जनानां प्रतीतिः। अत्र सम्बन्धः संयोगसम्बन्धः अस्ति। लक्षणायाः लक्षणे अस्य कारणस्य निवेशस्य उद्देश्यम् अस्ति यत् लक्षणायाः लक्षणं कदाचित् असम्बद्धार्थे न प्रतीयेत्। यथा गंगायां घोषः इत्यत्र असम्बद्धार्थस्य यमुनायाः तटस्य प्रतीति अनेन प्रयोगेण न भवेत्। यदि वयं तद्युक्ते इति पदं लक्षणे न स्थापयिष्यामः तदा गंगायाः तटस्य स्थाने यमुनायाः तटार्थेऽपि लक्षणस्य अतिव्याप्तिः भविष्यति। अन्योर्थः इत्यस्य पदस्य अर्थः मुख्यार्थात् अन्योर्थः नास्ति। यदि वयम् एवं स्वीकरिष्यामः तदा उपर्युक्ते उदाहरणे यत्र मुख्यार्थेन लक्षणार्थः पृथक् भवति तत्र अस्य लक्षणस्य अव्याप्तिः भविष्यति। अतः नवीनाः वदन्ति यत् अत्र मुख्यार्थस्य तात्पर्यं मुख्यार्थ तावच्छेदकतातिरिक्त धर्मावच्छिन्नः इति अस्ति। एवं प्रकारेण काकेभ्यो दधिरक्ष्यताम् इत्यत्र मुख्यार्थ तावच्छेदकः काकत्वम् अस्ति। तस्मात् अन्यो धर्मः दध्युपघातकत्वम् अस्ति। अत्र
तदवच्छिन्ने काकपदस्य लक्षणा अस्ति। एवमेव रामोऽस्मि सर्वं सहे इत्यत्र मुख्यार्थ तावच्छेदकः रामत्वम् अस्ति। तदतिरिक्तो धर्मः दुःख सहिष्णुत्वम् अस्ति। अत्र तदवच्छिन्ने राम पदस्य लक्षणा अस्ति। तृतीयं कारणं रूढिः। कलिंगो साहसिका इत्यस्मिन् उदाहरणे रूढिवशात् अयं प्रयोगः अस्ति। एषः प्रतीतिः अत्र रूढिवशात् दृश्यते। लक्षणायाः चतुर्थं कारणं प्रयोजनम् अस्ति। कुत्रचित् प्रयोजनवशात् अपि लक्षणा भवति। अतएव तृतीयचतुर्थयोः कारणयोः कस्यचित् एकस्य एव उपस्थितिः भवति। अतएव लक्षणकारः विश्वनाथः वदति रूढे प्रयोजनाद् वा अर्थात् विकल्पेन कुत्रचित् रूढी स्यात्, यत्र रूढी न स्यात् तत्र प्रयोजनं भवेत्। लक्षणायां प्रयोजनस्य महत्त्वम् अत्यधिकम् अस्ति। प्रयोजनं विना कश्चिदपि जनः किमपि कार्यं न करोति। यथा कश्चित् जनः वदति गंगायां घोषः। अत्र गंगा शब्दस्य मुख्य अर्थः अस्ति जलप्रवाह धारा रूपः। जलप्रवाहे अर्थात् धारायां घोषस्य अर्थात् वसतेः संभावना नास्ति। वसतेः स्थापना जलप्रवाहे भवितुमेव न शक्यते। तथापि सः प्रयोगं करोति गंगायां घोषः। तर्हि किमर्थं प्रयोगं करोति? सः एवमपि वक्तुं शक्नोति यत् गंगातटे मम घोषः अस्ति, परन्तु गंगातटे मम घोषः इति कथने तस्य प्रयोजनस्य पूर्तिः न भवति। तस्य प्रयोजनम् अस्ति, सः चिन्तयति, सः जनान् बोधयितुम् इच्छति यत् गंगायाः यानि शीतत्वानि पावनत्वं ये गुणाः सन्ति ते गुणाः अस्माकं वसतौ विद्यन्ते। अतः मुख्यार्थेन बाधो जलप्रवाहेन संबद्धस्य अन्यस्य अर्थस्य अर्थात् तटस्य प्रतीतिः सामीप्यादि संबंधेन लक्षणया भवति। अस्य प्रयोगस्य पृष्ठे प्रयोजनं तदेव अस्ति यत् सः जनः गंगा तटस्य यानि ये शैत्य पावनत्वादयाः गुणाः सन्ति तेषां बोधनं स्वकीये घोषे कारयितुम् इच्छति। सः वदति यत् एते शैत्यपावनत्वादयाः गुणाः मम घोषे विद्यन्ते। एतदर्थम् एव सः लक्षणायाः प्रयोगं करोति। अत्र लक्षणायाः प्रयोगस्य पृष्ठे एतदेव प्रयोजनम् अस्ति। अत्र एवमपि ज्ञातव्यं यत् प्रयोजनस्य प्रतीतिः लक्षणया अपि भवितुं न शक्यते। यतोहि एका शक्तिः एकम् अर्थं प्रकाश्य एव विरमति। एकस्य अर्थस्य प्रतीतेः अनन्तरं तस्याः शक्तेः विरमणात् द्वितीयस्य अर्थस्य प्रतीति तया भवितुं न शक्यते। एका शक्ति एकम् एव अर्थं बोधति, तदनन्तरं तस्याः शक्तेः समापनात्। अतः प्रयोजनस्य सिद्धिः कथं भवेत्? तदर्थं तु एका अन्या शक्ति चिन्तनीया। सा शक्ति न अविधा भवितुं शक्नोति, न व्यञ्जना भवितुं शक्नोति।
तात्पर्याशक्तिः अपि सा भवितुं न शक्नोति। अन्या शक्तिः अस्ति व्यञ्जना। अतः व्यञ्जनायाः चिन्तनं, विचारणं, कल्पनम् आवश्यकम् अस्ति। अनया व्यञ्जनया एव शैत्य पावनत्वादीनां गुणानां प्रतीतिः भवति। कारिकायाम् अर्पिता शब्दस्य अर्थः स्वाभाविकेतरा ईश्वरानुद्भाविता वा अस्ति। अस्य तात्पर्यम् अस्ति यत् लक्षणाशक्तिः तथा स्वाभाविकी शक्तिः नास्ति यथा अविधाशक्तिः अस्ति। इयम् अविधावत् स्वाभाविकी नास्ति। इयं लक्षणाशक्तिः अर्थनिष्ठा शक्तिः अस्ति, शब्दनिष्ठा शक्तिः नास्ति। अभिधायां किं भवति? अविधा तु ईश्वरोद्भाविता, अर्थात ईश्वरेण स्थापिता शक्तिः अस्ति। या शक्ति शब्दस्य संकेतितार्थं प्रतिशब्दम् एकः यः संकेतितार्थः मुख्यार्थः अविधेयार्थः भवति, तस्य बोधनम् अविधा शक्ति करोति। यदा अविधा शक्त्या कस्यचित् पदस्य अर्थस्य बोधनं न भवति, तदा अन्यस्या शक्तेः आवश्यकता भवति। सा शक्ति लक्षणा। लक्षणा शक्तिः सामान्यतया शब्दाश्रिता न भवति। स तु अर्थनिष्ठा अस्ति, शब्दनिष्ठा नास्ति यथा अविधा भवति। शब्दे एतस्याः आरोपः क्रियते। अब किमर्थम् आरोपः क्रियते? प्रश्नः उदेति। तो लक्षणा यदि शब्दे आरोपिता न भवेत् तदा शब्दबोधः न भविष्यति। कारणं शब्दबोधे लक्ष्यार्थस्य भानम् एव न भवेत्। यतोहि यः अर्थः शब्देन प्रकटितः न भवति तस्य भानं शब्दबोधे न भवति। अतएव लक्षणा शब्दव्यापारस्य मान्यता आवश्यकी अस्ति। अस्मिन्नेव प्रसंगे काव्यप्रकाशकारः आचार्य मम्मटः रूढिलक्षणायाः एकम् उदाहरणं दत्तवान् अस्ति। तद् उदाहरणम् अस्ति कर्मणि कुशलः। सः वदति रूढिवशात् अत्र लक्षणा अस्ति। रूढिलक्षणायाः यत् तस्य उदाहरणम् अस्ति तस्मिन् विषये वयं विचारं कुर्मः। सः कर्मणि कुशलः इति उदाहरणं ददाति। अस्य व्याख्यां कुर्वन् सः वदति, अस्य तात्पर्यम् अस्ति यत् कुशलः इत्यस्य कुशान् लाति इति कुशलः इति व्युत्पत्तिलभ्यार्थः अस्य पदस्य अर्थः अस्ति। अस्य व्युत्पत्तिलभ्यार्थः यः अर्थः अस्ति कुशान् लाति इति कुशलः, सः अस्य मुख्यार्थः भवितुं न शक्नोति। यतोहि कुशलपदस्य प्रवृत्तिलभ्यार्थस्तु चतुरः एव अस्ति और चतुर अर्थः तस्य तु बाधा एव नास्ति। अतः अत्र लक्षणा नास्ति इति तात्पर्यम् अस्ति साहित्यदर्पणकारस्य। सः वदति यदि वयं प्रवृत्तिलभ्यार्थं मुख्यार्थं न मत्वा केवलं व्युत्पत्तिलभ्यार्थम् एव मुख्यम् अर्थं स्वीकरिष्यामः तर्हि गौः शेते। अर्थात गौः शब्दः गम धातोः निष्पन्ना भवति। गम धातोः अर्थः भवति गमनम्, अर्थात सततं गमनं स्यात्। अब गौः जीवः कदाचित् शयनं करोति, अब अर्थः अस्ति गमनं,
यदा शयनं करिष्यति तदा गमनं तु न भविष्यति, परन्तु लोके किं वयं व्यवहारे पश्यामः यत् गौ शयनमपि करोति। अतः गौ शेते इत्यत्र अपि लक्षणा स्वीकरणीया भविष्यति। यतोहि गौपदस्य व्युत्पत्तिलभ्यार्थः अस्ति गमेर्डोः इत्यनेन सूत्रेण डी प्रत्ययेन निष्पन्नस्य गोशब्दस्य शयनकाले अन्वार्थता असंभवा अस्ति। अतः अत्रापि लक्षणा स्वीकरणीया भविष्यति। अतएव आचार्य विश्वनाथा वदति कुशलपदस्य कुशग्राहकरूपार्थः मुख्यार्थः नास्ति, तस्य मुख्यार्थः तु चतुरः एव अस्ति। अतः तत्र लक्षणा स्वीकरणस्य आवश्यकता नास्ति। एवं प्रकारेण वयम् अद्य लक्षणायाः स्वरूपं ज्ञातवन्तः। लक्षणायाः यानि कारणानि सन्ति, चत्वारि कारणानि, मुख्यार्थबाधः, तेन सह सम्बन्धः, अन्यार्थस्य प्रतीतिः, रूढिः, प्रयोजनं वा इति चत्वारि कारणानि ज्ञातवन्तः। श्वः वयम् अस्याः मुख्यान् षोडशभेदान् च ज्ञास्यामः। आगामिनि पाठे वयं लक्षणायाः षोडशभेदान् ज्ञास्यामः।